गणपति अथर्वशीर्ष पाठा विधेयाम। हरि ओम ओम भद्रं कर्णेभिः शृणुयाम देवाः पश्यैमाच्छभिर्जजत्राः स्थिरेरङ्गे तुष्टुवागुंसस्तनूभिर्व्यसे महि देवहितं जदायुः। ओम नमस्ते गणपतये तुमेव प्रत्यक्षं तत्त्वमसि तुमेव केवलं कर्तासि तुमेव केवलं धर्तासि तुमेव केवलं हर्तासि तुमेव सर्वं खलविदं ब्रह्मासि तुम साक्षादात्मासि नित्यमृतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवचोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाग्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदितं तत्तो जायते सर्वं जगदितं त्वत्तस्तिष्ठति सर्वं जगदितं त्वयलयमेष्यति सर्वं जगदितं त्वय प्रत्येति त्वं भूमिरापो अनलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मा भूर्भुवस्वरो गणाधिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वार परतरा अर्धेन्दुलसितं तारेण रुद्धम् एतत्तौ मनुस्वरूपं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नाद सन्धानं संहिता सन्धिः शैषा गणेश विद्या गणक ऋषिः निश्चित गायत्री छन्दः श्रीमहागणपतिर्देवता ओम गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुरहस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादो प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो भ्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अतुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदथर्वशीरो योधीते स ब्रह्मभूयाय कल्पते स सर्वतः सुखमेधते स पञ्चमहापातकोपातकात् प्रमुच्यते सायमधीयानो दिवस्कृतं पापं नाशयति प्रातरधीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति धर्मार्थकाममोक्षं च विन्दति इदमथर्वशीर्षम् अवशिष्याय न देयं यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनाद्यं यमकाममधीते तमतमनेन साधयेत अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्धा मनुषञ्जपति स विद्यावान् भवति इत्याथर्णववाक्यं ब्रह्माद्याचरणं विद्या न विभेदि कदाचनेति यो दूर्वां कुरेर्यति स वैश्रवणोपमो भवति यो लाजेर्यति स यशोवान् भवति स मेधावान् भवति यो मोदकशास्त्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते अष्टो ब्राह्मणान् सम्यग्राहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमा शनिधो वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स महाप्रत्यवायात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति एवं वेद इत्युपनिषदा सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै
हवावहे तेजस्विनामधीतमा विद्विषावहे। ओम शांति शांति शांति। हरि ओम श्री गणपति सेवायाम अवधारया। आगे कलश में चढ़ा दो उधर। हरि ओम श्री गणपति सेवायाम अवधारयामि।